अथातो गण्डूषादिविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। चतुष्प्रकारो गण्डूषः। चतुष्प्रकारो गण्डूषः। स्निग्धः शमनशोधनौ। स्निग्धः शमनशोधनौ। रोपणश्च त्रयस्तत्र। रोपणश्च त्रयस्तत्र। त्रिषु योज्याश्चलादिषु। त्रिषु योज्याश्चलादिषु। चतुष्प्रकारो गण्डूषस्निग्धः शमनशोधनौ। चतुष्प्रकारो गण्डूषस्निग्धः शमनशोधनौ। रोपणश्च त्रयस्तत्र त्रिषु योज्याश्चलादिषु। रोपणश्च त्रयस्तत्र त्रिषु योज्याश्चलादिषु। चतुष्प्रकारो गण्डूषस्निग्धः शमनशोधनौ। रोपणश्च त्रयस्तत्र त्रिषु योज्याश्चलादिषु। चतुष्प्रकारो गण्डूषस्निग्धः शमनशोधनौ। रोपणश्च त्रयस्तत्र त्रिषु योज्याश्चलादिषु। अन्त्यो व्रणघ्नस्निग्धोऽत्र। अन्त्यो व्रणघ्नस्निग्धोऽत्र। स्वाद्वं लपटुसाधितैः। स्वाद्वं लपटुसाधितैः। स्नेहैः संशमनस्तिक्त। स्नेहैः संशमनस्तिक्त। कषायमधुरौषधैः। कषायमधुरौषधैः। अन्त्यो व्रणघ्नस्निग्धोऽत्र स्वाद्वं लपटुसाधितैः। अन्त्यो व्रणघ्नस्निग्धोऽत्र स्वाद्वं लपटुसाधितैः। स्नेहैः संशमनस्तिक्तकषायमधुरौषधैः। स्नेहैः संशमनस्तिक्तकषायमधुरौषधैः। अन्त्यो व्रणघ्नस्निग्धोऽत्र स्वाद्वं लपटुसाधितैः। स्नेहैः संशमनस्तिक्तकषायमधुरौषधैः। अन्त्यो व्रणघ्नस्निग्धोऽत्र स्वाद्वं लपटुसाधितैः। स्नेहैः संशमनस्तिक्तकषायमधुरौषधैः। शोधनस्तिक्तकट्वम्ल। शोधनस्तिक्तकट्वम्ल। पटूष्णैरोपणः पुनः। पटूष्णैरोपणः पुनः। कषायतिक्तकैस्तत्र। कषायतिक्तकैस्तत्र। स्नेहः क्षीरं मधूदकम्। स्नेहः क्षीरं मधूदकम्। शोधनस्तिक्तकट्वम्लपटूष्णैरोपणः पुनः। शोधनस्तिक्तकट्वम्लपटूष्णैरोपणः पुनः। कषायतिक्तकैस्तत्र स्नेहः क्षीरं मधूदकम्। कषायतिक्तकैस्तत्र स्नेहः क्षीरं मधूदकम्। शोधनस्तिक्तकट्वम्लपटूष्णैरोपणः पुनः। कषायतिक्तकैस्तत्र स्नेहः क्षीरं मधूदकम्। शोधनस्तिक्तकट्वम्लपटूष्णैरोपणः पुनः। कषायतिक्तकैस्तत्र स्नेहः क्षीरं मधूदकम्। शुक्तं मद्यं रसोमूत्रम्। शुक्तं मद्यं रसोमूत्रम्। धान्याम्लं च यथायथम्। धान्याम्लं च यथायथम्। कल्कैर्युक्तं विपक्वं वा। कल्कैर्युक्तं विपक्वं वा। यथा स्पर्शं प्रयोजयेत्। यथा स्पर्शं प्रयोजयेत्। शुक्तं मद्यं रसोमूत्रं धान्याम्लं च यथायथम्। शुक्तं मद्यं रसोमूत्रं धान्याम्लं च यथायथम्। कल्कैर्युक्तं विपक्वं वा यथा स्पर्शं प्रयोजयेत्। कल्कैर्युक्तं विपक्वं वा यथा स्पर्शं प्रयोजयेत्। शुक्तं मद्यं रसोमूत्रं धान्याम्लं च यथायथम्। कल्कैर्युक्तं विपक्वं वा यथा स्पर्शं प्रयोजयेत्। शुक्तं मद्यं रसोमूत्रं धान्याम्लं च यथायथम्। कल्कैर्युक्तं विपक्वं वा यथा स्पर्शं प्रयोजयेत्। दन्तहर्षे दन्तचाले। दन्तहर्षे दन्तचाले। मुखरोगे च वातिके। मुखरोगे च वातिके। सुखोष्णमथवा शीतम्। सुखोष्णमथवा शीतम्। तिलकल्कोदकं हितम्। तिलकल्कोदकं हितम्। दन्तहर्षे दन्तचाले मुखरोगे च वातिके। दन्तहर्षे दन्तचाले मुखरोगे च वातिके। सुखोष्णमथवा शीतं तिलकल्कोदकं हितम्। सुखोष्णमथवा शीतं तिलकल्कोदकं हितम्। दन्तहर्षे दन्तचाले मुखरोगे च वातिके। सुखोष्णमथवा शीतं तिलकल्कोदकं हितम्। दन्तहर्षे दन्तचाले मुखरोगे च वातिके। सुखोष्णमथवा शीतं तिलकल्कोदकं हितम्। गण्डूषधारणे नित्यं। गण्डूषधारणे नित्यं। तैलं मांसरसोऽथवा। तैलं मांसरसोऽथवा। ऊषादाहान्विते पाके। ऊषादाहान्विते पाके। शते चागन्तु सम्भवे। शते चागन्तु सम्भवे। गण्डूषधारणे नित्यं तैलं मांसरसोऽथवा। गण्डूषधारणे नित्यं तैलं मांसरसोऽथवा। ऊषादाहान्विते पाके क्षते चागन्तु सम्भवे। ऊषादाहान्विते पाके क्षते चागन्तु सम्भवे। गण्डूषधारणे नित्यं तैलं मांसरसोऽथवा। ऊषादाहान्विते पाके क्षते चागन्तु सम्भवे। गण्डूषधारणे नित्यं तैलं मांसरसोऽथवा। ऊषादाहान्विते पाके क्षते चागन्तु सम्भवे। विषे क्षाराग्निदग्धे च। विषे क्षाराग्निदग्धे च। सर्पिर्धार्यं पयोऽथवा। सर्पिर्धार्यं पयोऽथवा। वैषद्यं जनयत्याशु। वैषद्यं जनयत्याशु। सन्दधाति मुखे व्रणान्। सन्दधाति मुखे व्रणान्। विषे क्षाराग्निदग्धे च। सर्पिर्धार्यं पयोऽथवा। विषे क्षाराग्निदग्धे च। सर्पिर्धार्यं पयोऽथवा। वैषद्यं जनयत्याशु। सन्दधाति मुखे व्रणान्। वैषद्यं जनयत्याशु। सन्दधाति मुखे व्रणान्। विषे क्षाराग्निदग्धे च। सर्पिर्धार्यं पयोऽथवा। वैषद्यं जनयत्याशु। सन्दधाति मुखे व्रणान्। विषे क्षाराग्निदग्धे च। सर्पिर्धार्यं पयोऽथवा। वैषद्यं जनयत्याशु। सन्दधाति मुखे व्रणान्। दाहतृष्णाप्रशमनं। दाहतृष्णाप्रशमनं। मधुगण्डूषधारणं। मधुगण्डूषधारणं। धान्याम्लमास्य वैरस्य। धान्याम्लमास्य वैरस्य। मलदौर्गन्ध्यनाशनं। मलदौर्गन्ध्यनाशनं। दाहतृष्णाप्रशमनं मधुगण्डूषधारणं। दाहतृष्णाप्रशमनं मधुगण्डूषधारणं। धान्याम्लमास्य वैरस्य मलदौर्गन्ध्यनाशनं। धान्याम्लमास्य वैरस्य मलदौर्गन्ध्यनाशनं। दाहतृष्णाप्रशमनं मधुगण्डूषधारणं। धान्याम्लमास्य वैरस्य मलदौर्गन्ध्यनाशनं। दाहतृष्णाप्रशमनं मधुगण्डूषधारणं। धान्याम्लमास्य वैरस्य मलदौर्गन्ध्यनाशनं। तदेवालवणं शीतं। तदेवालवणं शीतं। मुखशोषहरं परम्। मुखशोषहरं परम्। आशुक्षाराम्बुगण्डूषः। आशुक्षाराम्बुगण्डूषः। भिनत्ति श्लेष्मणश्चयम्। भिनत्ति श्लेष्मणश्चयम्। तदेवालवणं शीतं मुखशोषहरं परम्। तदेवालवणं शीतं मुखशोषहरं परम्। आशुक्षाराम्बुगण्डूषो भिनत्ति श्लेष्मणश्चयम्। आशुक्षाराम्बुगण्डूषो भिनत्ति श्लेष्मणश्चयम्। तदेवालवणं शीतं मुखशोषहरं परम्। आशुक्षाराम्बुगण्डूषो भिनत्ति श्लेष्मणश्चयम्। तदेवालवणं शीतं मुखशोषहरं परम्। आशुक्षाराम्बुगण्डूषो भिनत्ति श्लेष्मणश्च यम्। सुखोष्णोदकगण्डूषैः। सुखोष्णोदकगण्डूषैः। जायते वक्त्रलाघवम्। जायते वक्त्रलाघवम्। निवाते सातपे स्विन्न। निवाते सातपे स्विन्न। मृदितस्कन्धकन्धरः। मृदितस्कन्धकन्धरः। सुखोष्णोदकगण्डूषैर्जायते वक्त्रलाघवम्। सुखोष्णोदकगण्डूषैर्जायते वक्त्रलाघवम्। निवाते सातपे स्विन्न मृदितस्कन्धकन्धरः। निवाते सातपे स्विन्न मृदितस्कन्धकन्धरः। सुखोष्णोदकगण्डूषैर्जायते वक्त्रलाघवम्। निवाते सातपे स्विन्न मृदितस्कन्धकन्धरः। सुखोष्णोदकगण्डूषैर्जायते वक्त्रलाघवम्। निवाते सातपे स्विन्न मृदितस्कन्धकन्धरः। गण्डूषमपि बन्किञ्चित्। गण्डूषमपि बन्किञ्चित्। उन्नतास्यो विधारयेत्। उन्नतास्यो विधारयेत्। कफपूर्णास्यता यावत्। कफपूर्णास्यता यावत्। स्रवद्घ्राणाक्षताथवा। स्रवद्घ्राणाक्षताथवा। गण्डूषमपि बन्किञ्चिदुन्नतास्यो विधारयेत्। गण्डूषमपि बन्किञ्चिदुन्नतास्यो विधारयेत्। कफपूर्णास्यता यावत् स्रवद्घ्राणाक्षताथवा। कफपूर्णास्यता यावत् स्रवद्घ्राणाक्षताथवा। गण्डूषमपि बन्किञ्चिदुन्नतास्यो विधारयेत्। कफपूर्णास्यता यावत् स्रवद्घ्राणाक्षताथवा। गण्डूषमपि बन्किञ्चिदुन्नतास्यो विधारयेत्। कफपूर्णास्यता यावत् स्रवद्घ्राणाक्षताथवा। असञ्चार्यो मुखे पूर्णे। असञ्चार्यो मुखे पूर्णे। गण्डूषः कवलोऽन्यथा। गण्डूषः कवलोऽन्यथा। असञ्चार्यो मुखे पूर्णे गण्डूषः कवलोऽन्यथा। असञ्चार्यो मुखे पूर्णे गण्डूषः कवलोऽन्यथा। मन्याशिरः कर्णमुखाक्षिरोगाः। मन्याशिरः कर्णमुखाक्षिरोगाः। प्रसेककण्ठामयवक्त्रशोषाः। प्रसेककण्ठामयवक्त्रशोषाः। हृल्लासतन्द्रारुचिपीनसाश्च। हृल्लासतन्द्रारुचिपीनसाश्च। साध्या विशेषात् कवलग्रहेण। साध्या विशेषात् कवलग्रहेण। मन्याशिरः कर्णमुखाक्षिरोगाः प्रसेककण्ठामयवक्त्रशोषाः। मन्याशिरः कर्णमुखाक्षिरोगाः प्रसेककण्ठामयवक्त्रशोषाः। हृल्लासतन्द्रारुचिपीनसाश्च साध्या विशेषात् कवलग्रहेण। हृल्लासतन्द्रारुचिपीनसाश्च साध्या विशेषात् कवलग्रहेण। मन्याशिरः कर्णमुखाक्षिरोगाः प्रसेककण्ठामयवक्त्रशोषाः। हृल्लासतन्द्रारुचिपीनसाश्च साध्या विशेषात् कवलग्रहेण। मन्याशिरः कर्णमुखाक्षिरोगाः प्रसेककण्ठामयवक्त्रशोषाः। हृल्लासतन्द्रारुचिपीनसाश्च साध्या विशेषात् कवलग्रहेण। कल्कोरसक्रियाचूर्णः। कल्कोरसक्रियाचूर्णः। त्रिविधं प्रतिसारणम्। त्रिविधं प्रतिसारणम्। कल्कोरसक्रियाचूर्णस्त्रिविधं प्रतिसारणम्। कल्कोरसक्रियाचूर्णस्त्रिविधं प्रतिसारणम्। युञ्ज्यात्तत्कफरोगेषु। युञ्ज्यात्तत्कफरोगेषु। गण्डूषविहितौषधैः। गण्डूषविहितौषधैः। मुखालेपस्त्रिधा दोष। मुखालेपस्त्रिधा दोष। विषः वर्णकृच्च सः। विषः वर्णकृच्च सः। युञ्ज्यात्तत्कफरोगेषु गण्डूषविहितौषधैः। युञ्ज्यात्तत्कफरोगेषु गण्डूषविहितौषधैः। मुखालेपस्त्रिधा। मुखालेपस्त्रिधा दोषविषः वर्णकृच्च सः। मुखालेपस्त्रिधा दोषविषः वर्णकृच्च सः। युञ्ज्यात्तत्कफरोगेषु गण्डूषविहितौषधैः। मुखालेपस्त्रिधा दोषविषः वर्णकृच्च सः। युञ्ज्यात्तत्कफरोगेषु गण्डूषविहितौषधैः। मुखालेपस्त्रिधा दोषविषः वर्णकृच्च सः। उष्णो वातकफेशस्तः। उष्णो वातकफेशस्तः। शेषेष्वत्यर्थशीतलः। शेषेष्वत्यर्थशीतलः। त्रिप्रमाणश्चतुर्भाग। त्रिप्रमाणश्चतुर्भाग। त्रिभागार्धाङ्गुलोन्नतिः। त्रिभागार्धाङ्गुलोन्नतिः। उष्णो वातकफेशस्तशेषेष्वत्यर्थशीतलः। उष्णो वातकफेशस्तशेषेष्वत्यर्थशीतलः। त्रिप्रमाणश्चतुर्भागत्रिभागार्धाङ्गुलोन्नतिः। त्रिप्रमाणश्चतुर्भागत्रिभागार्धाङ्गुलोन्नतिः। उष्णो वातकफेशस्तशेषेष्वत्यर्थशीतलः। त्रिप्रमाणश्चतुर्भागत्रिभागार्धाङ्गुलोन्नतिः। उष्णो वातकफेशस्तशेषेष्वत्यर्थशीतलः। त्रिप्रमाणश्चतुर्भागत्रिभागार्धाङ्गुलोन्नतिः। अशुष्कस्य स्थितिस्तस्य। अशुष्कस्य स्थितिस्तस्य। शुष्को दूषयति छविम्। शुष्को दूषयति छविम्। तमार्द्रयित्वा पनयेत्। तमार्द्रयित्वा पनयेत्। तदन्तेऽभ्यङ्गमाचरेत्। तदन्तेऽभ्यङ्गमाचरेत्। अशुष्कस्य स्थितिस्तस्य शुष्को दूषयति छविम्। अशुष्कस्य स्थितिस्तस्य शुष्को दूषयति छविम्। तमार्द्रयित्वा पनयेत् तदन्तेऽभ्यङ्गमाचरेत्। तमार्द्रयित्वा पनयेत् तदन्तेऽभ्यङ्गमाचरेत्। अशुष्कस्य स्थितिस्तस्य शुष्को दूषयति छविम्। तमार्द्रयित्वा पनयेत् तदन्तेऽभ्यङ्गमाचरेत्। अशुष्कस्य स्थितिस्तस्य शुष्को दूषयति छविम्। तमार्द्रयित्वा पनयेत् तदन्तेऽभ्यङ्गमाचरेत्। विवर्जयेद्दिवा स्वप्न। विवर्जयेद्दिवा स्वप्न। भाष्याज्ञातपशुक्रुधः। भाष्याज्ञातपशुक्रुधः। न योज्यः पीनसे जीर्णे। न योज्यः पीनसे जीर्णे। दत्तनस्येहनुग्रहे। दत्तनस्येहनुग्रहे। विवर्जयेद्दिवा स्वप्नभाष्याज्ञातपशुक्रुधः। विवर्जयेद्दिवा स्वप्नभाष्याज्ञातपशुक्रुधः। न योज्यः पीनसे जीर्णे दत्तनस्येहनुग्रहे। न योज्यः पीनसे जीर्णे दत्तनस्येहनुग्रहे। विवर्जयेद्दिवा स्वप्नभाष्याज्ञातपशुक्रुधः। न योज्यः पीनसे जीर्णे दत्तनस्येहनुग्रहे। विवर्जयेद्दिवा स्वप्नभाष्याज्ञातपशुक्रुधः। न योज्यः पीनसे जीर्णे दत्तनस्येहनुग्रहे। अरोचके जागरिते। अरोचके जागरिते। स तु हन्ति सुयोजितः। स तु हन्ति सुयोजितः। अकालपलितव्यङ्ग। अकालपलितव्यङ्ग। वलीतिमिरनीलिकाः। वलीतिमिरनीलिकाः। अरोचके जागरिते स तु हन्ति सुयोजितः। अरोचके जागरिते स तु हन्ति सुयोजितः। अकालपलितव्यङ्गवलीतिमिरनीलिकाः। अकालपलितव्यङ्गवलीतिमिरनीलिकाः। अरोचके जागरिते स तु हन्ति सुयोजितः। अकालपलितव्यङ्गवलीतिमिरनीलिकाः। अरोचके जागरिते स तु हन्ति सुयोजितः। अकालपलितव्यङ्गवलीतिमिरनीलिकाः। कोलमज्जावृषान्मूलम्। कोलमज्जावृषान्मूलम्। शाबरं गौरसर्षपाः। शाबरं गौरसर्षपाः। सिंहीमूलं तिलाः कृष्णा। सिंहीमूलं तिलाः कृष्णा। दार्वी त्वं निस्तुषायवाः। दार्वी त्वं निस्तुषायवाः। कोलमज्जावृषान्मूलं शाबरं गौरसर्षपाः। कोलमज्जावृषान्मूलं शाबरं गौरसर्षपाः। सिंहीमूलं तिलाः कृष्णा दार्वी त्वं निस्तुषायवाः। सिंहीमूलं तिलाः कृष्णा दार्वी त्वं निस्तुषायवाः। कोलमज्जावृषान्मूलं शाबरं गौरसर्षपाः। सिंहीमूलं तिलाः कृष्णा दार्वी त्वं निस्तुषायवाः। कोलमज्जावृषान्मूलं शाबरं गौरसर्षपाः। सिंहीमूलं तिलाः कृष्णा दार्वी त्वं निस्तुषायवाः। दर्भमूलहिमोशीर। दर्भमूलहिमोशीर। शिरीषमिषितण्डुलाः। शिरीषमिषितण्डुलाः। कुमुदोत्पलकल्हार। कुमुदोत्पलकल्हार। दूर्वा मधुकचन्दनम्। दूर्वा मधुकचन्दनम्। दर्भमूलहिमोशीर शिरीषमिषितण्डुलाः। दर्भमूलहिमोशीर शिरीषमिषितण्डुलाः। कुमुदोत्पलकल्हार दूर्वा मधुकचन्दनम्। कुमुदोत्पलकल्हार दूर्वा मधुकचन्दनम्। दर्भमूलहिमोशीर शिरीषमिषितण्डुलाः। कुमुदोत्पलकल्हार दूर्वा मधुकचन्दनम्। दर्भमूलहिमोशीर शिरीषमिषितण्डुलाः। कुमुदोत्पलकल्हार दूर्वा मधुकचन्दनम्। कालीयकतिलोशीर। कालीयकतिलोशीर। मांसीतगरपद्मकम्। मांसीतगरपद्मकम्। तालीसगुन्द्रा पुण्ड्राह्व। तालीसगुन्द्रा पुण्ड्राह्व। यष्टीकाशनता गुरु। यष्टीकाशनता गुरु। कालीयकतिलोशीर मांसीतगरपद्मकम्। कालीयकतिलोशीर मांसीतगरपद्मकम्। तालीसगुन्द्रा पुण्ड्राह्व यष्टीकाशनता गुरु। तालीसगुन्द्रा पुण्ड्राह्व यष्टीकाशनता गुरु। कालीयकतिलोशीर मांसीतगरपद्मकम्। तालीसगुन्द्रा पुण्ड्राह्व यष्टीकाशनता गुरु। कालीयकतिलोशीर मांसीतगरपद्मकम्। तालीसगुन्द्रा पुण्ड्राह्व यष्टीकाशनता गुरु। इत्यर्धार्धोदितालेपाः। इत्यर्धार्धोदितालेपाः। हेमन्तादिषु षट्स्मृताः। हेमन्तादिषु षट्स्मृताः। मुखालेपनशीलानां। मुखालेपनशीलानां। दृढं भवति दर्शनम्। दृढं भवति दर्शनम्। इत्यर्धार्धोदितालेपा हेमन्तादिषु षट्स्मृताः। इत्यर्धार्धोदितालेपा हेमन्तादिषु षट्स्मृताः। मुखालेपनशीलानां दृढं भवति दर्शनम्। मुखालेपनशीलानां दृढं भवति दर्शनम्। इत्यर्धार्धोदितालेपा हेमन्तादिषु षट्स्मृताः। मुखालेपनशीलानां दृढं भवति दर्शनम्। इत्यर्धार्धोदितालेपा हेमन्तादिषु षट्स्मृताः। मुखालेपनशीलानां दृढं भवति दर्शनम्। वदनं चापरिम्लानं। वदनं चापरिम्लानं। श्लक्ष्णं तामरसोपमम्। श्लक्ष्णं तामरसोपमम्। अभ्यङ्गसे कपिचवः। अभ्यङ्गसे कपिचवः। बस्तिश्चेति चतुर्विधम्। बस्तिश्चेति चतुर्विधम्। वदनं चापरिम्लानं श्लक्ष्णं तामरसोपमम्। वदनं चापरिम्लानं श्लक्ष्णं तामरसोपमम्। अभ्यङ्गसे कपिचवो बस्तिश्चेति चतुर्विधम्। अभ्यङ्गसे कपिचवो बस्तिश्चेति चतुर्विधम्। वदनं चापरिम्लानं श्लक्ष्णं तामरसोपमम्। अभ्यङ्गसे कपिचवो बस्तिश्चेति चतुर्विधम्। वदनं चापरिम्लानं श्लक्ष्णं तामरसोपमम्। अभ्यङ्गसे कपिचवो बस्तिश्चेति चतुर्विधम्। मूर्धतैलं बहुगुणम्। मूर्धतैलं बहुगुणम्। तद्विद्यादुत्तरोत्तरम्। तद्विद्यादुत्तरोत्तरम्। तत्राभ्यङ्गः प्रयोक्तव्यः। तत्राभ्यङ्गः प्रयोक्तव्यः। रौक्ष्यकण्डूमलादिषु। रौक्ष्यकण्डूमलादिषु। मूर्धतैलं बहुगुणं तद्विद्यादुत्तरोत्तरम्। मूर्धतैलं बहुगुणं तद्विद्यादुत्तरोत्तरम्। तत्राभ्यङ्गः प्रयोक्तव्यो रौक्ष्यकण्डूमलादिषु। तत्राभ्यङ्गः प्रयोक्तव्यो रौक्ष्यकण्डूमलादिषु। मूर्धतैलं बहुगुणं तद्विद्यादुत्तरोत्तरम्। तत्राभ्यङ्गः प्रयोक्तव्यो रौक्ष्यकण्डूमलादिषु। मूर्धतैलं बहुगुणं तद्विद्यादुत्तरोत्तरम्। तत्राभ्यङ्गः प्रयोक्तव्यो रौक्ष्यकण्डूमलादिषु। अरुंशिका शिरस्तोद। अरुंशिका शिरस्तोद। दाहपाकव्रणेषु तु। दाहपाकव्रणेषु तु। परिषेकः पिचुः केश। परिषेकः पिचुः केश। शातस्फुटनधूपने। शातस्फुटनधूपने। अरुंशिका शिरस्तोददाहपाकव्रणेषु तु। अरुंशिका शिरस्तोददाहपाकव्रणेषु तु। परिषेकः पिचुः केश शातस्फुटनधूपने। परिषेकः पिचुः केश शातस्फुटनधूपने। अरुंशिका शिरस्तोददाहपाकव्रणेषु तु। परिषेकः पिचुः केश शातस्फुटनधूपने। अरुंशिका शिरस्तोददाहपाकव्रणेषु तु। परिषेकः पिचुः केश शातस्फुटनधूपने। नेत्रस्तम्भे च बस्तिस्तु। नेत्रस्तम्भे च बस्तिस्तु। प्रसुप्त्यर्दितजागरे। प्रसुप्त्यर्दितजागरे। नासास्य शोषे तिमिरे। नासास्य शोषे तिमिरे। शिरोरोगे च दारुणे। शिरोरोगे च दारुणे। नेत्रस्तम्भे च बस्तिस्तु प्रसुप्त्यर्दितजागरे। नेत्रस्तम्भे च बस्तिस्तु प्रसुप्त्यर्दितजागरे। नासास्य शोषे तिमिरे शिरोरोगे च दारुणे। नासास्य शोषे तिमिरे शिरोरोगे च दारुणे। नेत्रस्तम्भे च बस्तिस्तु प्रसुप्त्यर्दितजागरे। नासास्य शोषे तिमिरे शिरोरोगे च दारुणे। नेत्रस्तम्भे च बस्तिस्तु प्रसुप्त्यर्दितजागरे। नासास्य शोषे तिमिरे शिरोरोगे च दारुणे। विधिस्तस्य निषण्णस्य। विधिस्तस्य निषण्णस्य। पीठे जानुसमे मृदौ। पीठे जानुसमे मृदौ। शुद्धाक्तस्मिन्न देहस्य। शुद्धाक्तस्मिन्न देहस्य। दिनान्ते गव्यमाहिषम्। दिनान्ते गव्यमाहिषम्। विधिस्तस्य निषण्णस्य पीठे जानुसमे मृदौ। विधिस्तस्य निषण्णस्य पीठे जानुसमे मृदौ। शुद्धाक्तस्मिन्न देहस्य दिनान्ते गव्यमाहिषम्। शुद्धाक्तस्मिन्न देहस्य दिनान्ते गव्यमाहिषम्। विधिस्तस्य निषण्णस्य पीठे जानुसमे मृदौ। शुद्धाक्तस्मिन्न देहस्य दिनान्ते गव्यमाहिषम्। विधिस्तस्य निषण्णस्य पीठे जानुसमे मृदौ। शुद्धाक्तस्मिन्न देहस्य दिनान्ते गव्यमाहिषम्। द्वादशाङ्गुलविस्तीर्णम्। द्वादशाङ्गुलविस्तीर्णम्। चर्मपट्टं शिरः समम्। चर्मपट्टं शिरः समम्। आकर्णबन्धनस्थानम्। आकर्णबन्धनस्थानम्। ललाटे वस्त्रवेष्टिते। ललाटे वस्त्रवेष्टिते। द्वादशाङ्गुलविस्तीर्णं चर्मपट्टं शिरः समम्। द्वादशाङ्गुलविस्तीर्णं चर्मपट्टं शिरः समम्। आकर्णबन्धनस्थानं ललाटे वस्त्रवेष्टिते। आकर्णबन्धनस्थानं ललाटे वस्त्रवेष्टिते। द्वादशाङ्गुलविस्तीर्णं चर्मपट्टं शिरः समम्। आकर्णबन्धनस्थानं ललाटे वस्त्रवेष्टिते। द्वादशाङ्गुलविस्तीर्णं चर्मपट्टं शिरः समम्। आकर्णबन्धनस्थानं ललाटे वस्त्रवेष्टिते। चैलवेणिकया बद्ध्वा। चैलवेणिकया बद्ध्वा। माषकल्केन लेपयेत्। माषकल्केन लेपयेत्। ततो यथा व्याधिश्रुतं। ततो यथा व्याधिश्रुतं। स्नेहं कोष्णं निषेचयेत्। स्नेहं कोष्णं निषेचयेत्। चैलवेणिकया बद्ध्वा माषकल्केन लेपयेत्। चैलवेणिकया बद्ध्वा माषकल्केन लेपयेत्। ततो यथा व्याधिश्रुतं स्नेहं कोष्णं निषेचयेत्। ततो यथा व्याधिश्रुतं स्नेहं कोष्णं निषेचयेत्। चैलवेणिकया बद्ध्वा माषकल्केन लेपयेत्। ततो यथा व्याधिश्रुतं स्नेहं कोष्णं निषेचयेत्। चैलवेणिकया बद्ध्वा माषकल्केन लेपयेत्। ततो यथा व्याधिश्रुतं स्नेहं कोष्णं निषेचयेत्। ऊर्ध्वं केशभुवो यावत्। ऊर्ध्वं केशभुवो यावत्। अङ्गुलं धारयेच्च तम्। अङ्गुलं धारयेच्च तम्। आवक्त्रनासिकोत्क्लेदात्। आवक्त्रनासिकोत्क्लेदात्। दशाष्टौ षट्चलादिषु। दशाष्टौ षट्चलादिषु। ऊर्ध्वं केशभुवो यावदङ्गुलं धारयेच्च तम्। ऊर्ध्वं केशभुवो यावदङ्गुलं धारयेच्च तम्। आवक्त्रनासिकोत्क्लेदाद्दशाष्टौ षट्चलादिषु। आवक्त्रनासिकोत्क्लेदाद्दशाष्टौ षट्चलादिषु। ऊर्ध्वं केशभुवो यावदङ्गुलं धारयेच्च तम्। आवक्त्रनासिकोत्क्लेदाद्दशाष्टौ षट्चलादिषु। ऊर्ध्वं केशभुवो यावदङ्गुलं धारयेच्च तम्। आवक्त्रनासिकोत्क्लेदाद्दशाष्टौ षट्चलादिषु। मात्रा सहस्राण्यरुजे। मात्रा सहस्राण्यरुजे। त्वेकं स्कन्धादिमर्दयेत्। त्वेकं स्कन्धादिमर्दयेत्। मुक्तस्नेहस्य परमम्। मुक्तस्नेहस्य परमम्। सप्ताहं तस्य सेवनम्। सप्ताहं तस्य सेवनम्। मात्रा सहस्राण्यरुजे त्वेकं स्कन्धादिमर्दयेत्। मात्रा सहस्राण्यरुजे त्वेकं स्कन्धादिमर्दयेत्। मुक्तस्नेहस्य परमं सप्ताहं तस्य सेवनम्। मुक्तस्नेहस्य परमं सप्ताहं तस्य सेवनम्। मात्रा सहस्राण्यरुजे त्वेकं स्कन्धादिमर्दयेत्। मुक्तस्नेहस्य परमं सप्ताहं तस्य सेवनम्। मात्रा सहस्राण्यरुजे त्वेकं स्कन्धादिमर्दयेत्। मुक्तस्नेहस्य परमं सप्ताहं तस्य सेवनम्। धारयेत् पूरणं कर्णे। धारयेत् पूरणं कर्णे। कर्णमूलं विमर्दयन्। कर्णमूलं विमर्दयन्। रुजस्यान्मार्दवं यावत्। रुजस्यान्मार्दवं यावत्। मात्रा शतमवेदने। मात्रा शतमवेदने। धारयेत् पूरणं कर्णे। कर्णमूलं विमर्दयन्। धारयेत् पूरणं कर्णे। कर्णमूलं विमर्दयन्। रुजस्यान्मार्दवं यावन्मात्रा शतमवेदने। रुजस्यान्मार्दवं यावन्मात्रा शतमवेदने। धारयेत् पूरणं कर्णे। कर्णमूलं विमर्दयन्। रुजस्यान्मार्दवं यावन्मात्रा शतमवेदने। धारयेत् पूरणं कर्णे। कर्णमूलं विमर्दयन्। रुजस्यान्मार्दवं यावन्मात्रा शतमवेदने। यावत्पर्येति हस्ताग्रम्। यावत्पर्येति हस्ताग्रम्। दक्षिणं जानुमण्डलम्। दक्षिणं जानुमण्डलम्। निमेषोन्मेषकालेन। निमेषोन्मेषकालेन। समं मात्रा तु सा स्मृता। समं मात्रा तु सा स्मृता। यावत्पर्येति हस्ताग्रं दक्षिणं जानुमण्डलम्। यावत्पर्येति हस्ताग्रं दक्षिणं जानुमण्डलम्। निमेषोन्मेषकालेन समं मात्रा तु सा स्मृता। निमेषोन्मेषकालेन समं मात्रा तु सा स्मृता। यावत्पर्येति हस्ताग्रं दक्षिणं जानुमण्डलम्। निमेषोन्मेषकालेन समं मात्रा तु सा स्मृता। यावत्पर्येति हस्ताग्रं दक्षिणं जानुमण्डलम्। निमेषोन्मेषकालेन समं मात्रा तु सा स्मृता। कचसदनसि तत्त्वपिञ्जरत्वं। कचसदनसि तत्त्वपिञ्जरत्वं। परिपुटनं शिरसः समीररोगान्। परिपुटनं शिरसः समीररोगान्। जयति जनयतीन्द्रियप्रसादं। जयति जनयतीन्द्रियप्रसादं। स्वरहनुमूर्धबलं च मूर्धतैलं। स्वरहनुमूर्धबलं च मूर्धतैलम्। कचसदनसि तत्त्वपिञ्जरत्वं। परिपुटनं शिरसः समीररोगान्। कचसदनसि तत्त्वपिञ्जरत्वं। परिपुटनं शिरसः समीररोगान्। जयति जनयतीन्द्रियप्रसादं। स्वरहनुमूर्धबलं च मूर्धतैलं। जयति जनयतीन्द्रियप्रसादं। स्वरहनुमूर्धबलं च मूर्धतैलम्। कचसदनसि तत्त्वपिञ्जरत्वं। परिपुटनं शिरसः समीररोगान्। जयति जनयतीन्द्रियप्रसादं। स्वरहनुमूर्धबलं च मूर्धतैलं। कचसदनसि तत्त्वपिञ्जरत्वं। परिपुटनं शिरसः समीररोगान्। जयति जनयतीन्द्रियप्रसादं। स्वरहनुमूर्धबलं च मूर्धतैलम्। इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने गण्डूषादिविधिर्नाम द्वाविंशोऽध्यायः।